ब्रह्मनामावली स्तोत्रम्। सकृच्छ्रवणमात्रेण ब्रह्मज्ञानं यतो भवेत् ब्रह्मज्ञानावलीमाला सर्वेषां मोक्षसिद्धये। असङ्गोऽहमसङ्गोऽहमसङ्गोऽहं पुनः पुनः सच्चिदानन्दरूपोऽहम् अहमेवाहमव्ययः। नित्यशुद्धविमुक्तोऽहं निराकारोऽहमव्ययः भूमानन्दस्वरूपोऽहम् अहमेवाहमव्ययः। नित्योऽहं निरवध्योऽहं निराकारोऽहमच्युतः परमानन्दरूपोऽहम् अहमेवाहमव्ययः। शुद्धचैतन्यरूपोऽहम् आत्मारामोऽहमेव च अखण्डानन्दरूपोऽहम् अहमेवाहमव्ययः। प्रत्यक्चैतन्यरूपोऽहं शान्तोऽहं प्रकृतेः परः शाश्वतानन्दरूपोऽहम् अहमेवाहमव्ययः। तत्त्वातीतः परात्माहं मध्यातीतः परशिवः मायातीतः परं ज्योतिः अहमेवाहमव्ययः। नानारूपव्यतीतोऽहं चिदाकारोऽहमच्युतः सुखरूपस्वरूपोऽहम् अहमेवाहमव्ययः। माया तत्कार्यदेहादि मम नास्त्येव सर्वदा स्वप्रकाशैकरूपोऽहम् अहमेवाहमव्ययः। गुणत्रयव्यतीतोऽहं ब्रह्मादीनां च साक्ष्यहम् अनन्तानन्तरूपोऽहम् अहमेवाहमव्ययः। अन्तर्यामि स्वरूपोऽहं कूटस्थः सर्वगोऽस्म्यहम् परमात्मस्वरूपोऽहम् अहमेवाहमव्ययः। निष्कलोऽहं निष्क्रियोऽहं सर्वात्माद्यः सनातनः अपरोक्षस्वरूपोऽहम् अहमेवाहमव्ययः। द्वन्द्वादिसाक्षिरूपोऽहम् अचलोऽहं सनातनः सर्वसाक्षिस्वरूपोऽहम् अहमेवाहमव्ययः। प्रज्ञानघन एवाहं विज्ञानघन एव च अकर्ताहमभोक्ताहम् अहमेवाहमव्ययः। निराधारस्वरूपोऽहं सर्वाधारोऽहमेव च आप्तकामस्वरूपोऽहम् अहमेवाहमव्ययः। तापत्रयविनिर्मुक्तो देहत्रयविलक्षणः अवस्थात्रयसाक्ष्यस्मि चाहमेवाहमव्ययः। दृग्दृश्यौ द्वौ पदार्थौ स्तः परस्परविलक्षणौ दृग्ब्रह्मदृश्यमायेति सर्ववेदान्तडिण्डिमः। अहं साक्षीति यो विद्या द्विविच्यैवं पुनः पुनः स एव मुक्तः सो विद्वानिति वेदान्तडिण्डिमः। घटकुड्यादिकं सर्वं मृत्तिकामात्रमेव च तद्वद् ब्रह्म जगत् सर्वमिति वेदान्तडिण्डिमः। ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः अनेन वेद्यं सच्छास्त्रमिति वेदान्तडिण्डिमः। ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः अनेन वेद्यं सच्छास्त्रमिति वेदान्तडिण्डिमः। अन्तर्ज्योतिर्बहिर्ज्योतिः प्रत्यग्ज्योतिः परात्परः ज्योतिर्ज्योतिः स्वयं ज्योतिरात्मा ज्योतिः शिवोऽस्म्यहम्। अन्तर्ज्योतिर्बहिर्ज्योतिः प्रत्यग्ज्योतिः परात्परः ज्योतिर्ज्योतिः स्वयं ज्योतिरात्मा ज्योतिः शिवोऽस्म्यहम्। इति श्रीमदादिशङ्कराचार्य ब्रह्मनामावली स्तोत्रम्।